तान् पूर्वयामि वेदाहुमहे वयं भगं विक्रमादितिं दक्षमश्रिधं अर्जमनं वरुणगुसो मम श्रिना सरस्वती नः सुभगा मयस्करत तन्नो वातो मयो भुगातु भेषजं तन्माता पृथिवी तत्पिता द्योः तद्रावाणः सोमसुतो मयो भुवस्तदक्षिणासिनो तन्धिष्णाजुगं लवीशानं जगतः सस्तु भस्वतिं धियं जिन्वमवसे उमहे वयं पूखानो जथा वेदसामसवृधे रक्षिता पायुरदब्धः स्वस्ते स्वस्ति न इन्द्रो वृधस्वाहा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामरुतः वृष्णिमातरः शुभं जावानो विदधे भुजगमयः अग्निर्वामनवः सूरचक्षुषो विश्वेनो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गे सुष्ठुवागुसस्तनु बिभसे महि देवहितं जदायुः शतमिन्नो शरदो हन्ति देवा जत्रा नक्षत्रा जलसन्तनूनाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यादिरिकथायुगन्तोः अदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितं तं पत्नीभिरनुगच्छेम देवाः पुत्रे भार्तिभिरुतवा हिरण्यैः नाकं गृह्णानाः सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवाः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जतः समीहसे ततो न अभयं कुरु प्रजाभ्यो भयं नः पशुभ्यः हरि